गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं गणनाथ सरस्वतीं रविशुक्रबृहस्पतिं पञ्चेतान् संस्मरे नित्यं वेदवाणीं प्रवर्तयेत्। सरस्वती नमस्तुभ्यं वरदे विद्यारूपिणी विश्वरूपी विशालाक्षी विद्यां देहि सरस्वती। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। श्रीमद्देवी भागवत महापुराणं प्रथमस्कन्धः अथ सप्तदशोऽध्यायः। श्रीसूत उवाच इत्युक्त्वा पितरं पुत्रपादयोः पतितः शुकः बद्धाञ्जलिर्वाचेदं गन्तुकामो महामनः। आपृच्छे त्वां महाभागग्राह्यं ते वचनं मया विदेहान् द्रष्टुमिच्छामि पालितान् जनकेन तु विना दण्डेन कथं राज्यं करोति जनकः किल। धर्मेण वर्तते लोको दण्डश्चेन्न भवेद्यदि धर्मस्य कारणं दण्डो मन्वादि प्रहितः सदा स कथं वर्तते तात संशयोऽयं महान् मम माता त्वयि बन्ध्या तद्वधावद्भाति विचेष्टितं गच्छामि त्वां महाभागो गच्छामि च परन्तप। सूत उवाच तं दृष्ट्वा गन्तुकामं च शुकं सत्यवती सुतः आलिङ्ग्योवाच पुत्रं तं ज्ञानिनं निःस्पृहं दृढं। व्यास उवाच स्वस्त्यस्तु ते शुकदीर्घायुर्भव पुत्रमहामते सत्यां वाचं प्रदत्त्वा मे गच्छतात यथा सुखम् आगन्तव्यं पुनर्गत्वा ममाश्रमम् अनुत्तमं न कुत्रापि च गन्तव्यं त्वया पुत्र कथञ्चन सुखं जीवामि पुत्राहं दृष्ट्वा ते मुखपङ्कजम् अपश्यन् दुःखमाप्नोमि प्राणास्त्वमसि मे श्रुतम्। दृष्ट्वा त्वं जनकं पुत्र सन्देहं विनिवर्तते च अत्रागत्य सुखं तिष्ठ वेदाध्यन् तत्परः। सूत उवाच इत्युक्त्वा शोविवाद्यार्य कृत्वा चैव प्रदक्षिणां चलितस्तरसातीव धनुर्मुक्तः सर्वो यथा सम्पश्यन् विविधान् देवास् लोकाश्च वित्तधर्मिणः वनानि पादपाश्चैव क्षेत्राणि फलितानि च आपसास्तप्यमानाश्च याजकान् दीक्षयान्वितान् योगाभ्यासरतान् योगिवान् प्रस्थान् वनोकषः शैवान् पाशुपताश्चैव सौराञ्चाक्ताश्च वैष्णवान् वीक्ष्य नानाविधान् धर्मान् जगामातिविस्मयं मुनि। वर्षद्वयेन मेरुं च समुल्लङ्घ्य महामती हिमाचलं च वर्षेण जगाम मिथिलां प्रति प्रविष्टो मिथिलां मध्ये पश्यन् सर्वविमुत्तमां प्रजाश्च सुखिता सर्वा सदाचाराः संस्थिताः शत्रा निवार्तस्तत्र कथयस्तकस्त्वमत्र समागतः किं ते कार्यं वदस्वेति पृष्टुस्तेन न चाब्रवीतो निसृत्य नगरद्वारस्थाणुरिवाचलः विस्मितोऽति हंसस्तस्थो वचो नोवाच किञ्चन। प्रतिहार उवाच ब्रूहि मुकोऽसि किं ब्रह्मन् किमर्थं त्वमिवागतः चलं च विना कार्यं न भवेदिति मे मतिः। राज्याज्ञया प्रवेष्टव्यं नगरेऽस्मिन् सदा द्विज अज्ञातकुलशीलस्य प्रवेशो नात्र सर्वथा तेजस्वी भाषि नूनं त्वं ब्राह्मणो वेदवित्तमा कुलं कार्यं च मे ब्रूहि यथेष्टं गच्छमानद। शुक उवाच यदर्थम् आगतोऽस्म्यत्र तत्प्राप्यं वचनान्तव विदेहनगरं द्रष्टुं प्रवेशो यत्र दुर्लभः मोहोऽयं मम दुर्बुद्धे समुल्लङ्घ्य गिरिद्वयं राजानं द्रष्टुकामोऽहं पर्यटन् समुपागतः वञ्चितोऽहं त्वयि स्वयं पित्रा दूषणं कस्य दीयते रामितोऽहं महाभागकर्मणा वा महीतले धनासा पुरुषस्येह परिभ्रमणकारणं सा मे नास्ति थाप्यत्र सम्प्राप्तोऽस्मि धर्मात् किल। निरासस्य सुखं नित्यं यदि मोहं न मज्जते निरासोऽहं महाभागमग्नोऽस्मिन् मोहसागरे कमेरुर्मिथिला क्वेयं पद्भ्यां च सम्पागतः परिश्रमं फलं किं मे वञ्चितो विधिना किल।
प्रारब्धं किल भोक्तव्यं शुभवाप्यथवा शुभम् उद्यमस्तदवसे नित्यं कार्यत्येव सर्वथा न तीर्थं न च वेदोत्र यदर्थं हि अमे श्रमः अप्रवेशपुरे जाते विदेहो नाम भूपतिः इत्युक्ता विरमामाशु माने भूत इवस्त ज्ञातो हि प्रतिहारेण ज्ञानी कश्चिद् द्विजोत्तमा सामपूर्वपाचाशो तं शक्ता शस्तं मुनिं गच्छ भूयत्र ते कार्यं यथेष्टं द्विजशक्तमाहम् अपराधो मम ब्रह्मन् निवारितवाहनम् अनहं तत्सन्तव्यं महाभागविमुक्तानां शिमाम्बल शुकवाच किं तेऽत्र दूषणं शक्तः परन्तन्त्रोषि सर्वदा प्रभुकार्यं प्रकर्तव्यं सेवकेन यथोचितं न भूपदूषणं चात्र यदहं रक्षतस्त्वया चोरशत्रुपरिज्ञानं कर्तव्यं सर्वथा बुधे ममेव सर्वथा दोषो यदहं सौपागत गरं परदेहेत्यल् लघुतायाश कारणं प्रतिहार उवाच किं सुखं द्विज किं दुःखं किं कार्यं शुभमिच्छता कशत्रुर्हितकर्ता को ब्रूहि सर्वमाद्य वै शुक उवाच द्वैविध्यं सर्वलोकेषु सर्वत्र द्विविधो जनाः रागी च विरागी च यतयोश्चित्तं द्विधा पुनः विरागी त्रिविधं कामं ज्ञातो ज्ञाताश्च मध्यमः रागी च द्विविध प्रोक्तो मूर्खश्च चतुरस्तथा चातुर्यं द्विविधं प्रोक्तं शास्त्रजं मतिजं तथा मतिस्तु द्विविधा लोके युक्ता युक्तेति सर्वथा प्रतिहार उवाच यदुक्तं भवता विद्वन्नार्थज्ञोऽहं द्विजोत्तमं तत्सर्वं विस्तरेणाद्य यथार्थं वद उत्सत्तमा शुक उवाच रागो यस्यास्ति संसारे स रागीच्युते त्यच्युते ध्रुवं दुःखं बहुविधं तस्य सुखं च विविधं पुनः धनं प्राप्य स्थानदारान् मानं च विजयं तथा यदा प्राप्य महद्दुःखं भवेत्तेव शनैः शनैः कार्यस्तस्य सुखोपाय कर्तव्यं सुखसाधनं तस्याराति स विज्ञेयः सुखविघ्नं करोति यः सुखोत्पादिता मित्रं रागयुक्तस्य सर्वदा चतुरो नैव मुह्येत मूर्खः सर्वत्र मुह्यति विरक्तस्यात्मरक्तस्य सुखमेकान्तसेवनम् आत्मानुचिन्तनं चैव वेदान्तस्य च चिन्तनं दुःखं यत्तदेतत्सर्वं हि संसारकथनादिकं शत्रवो भवस्तस्य विज्ञस्य शुभमिच्छतः कामक्रोध प्रमादश्च शत्रवो विविधा समृताः बन्धुसन्तोष एवास्य नान्योऽस्ति भुवनत्रये श्रुत उवाच तच्छ्रुत्वा वचनं तस्य मत्वा तं ज्ञानिनं द्विजं शत्या प्रवेशयामास कक्षां चाति मनोरमां नगरं वीक्षमाणः शस्त्रे विद्यजनसङ्कुलं नानाविपणिद्रव्याढ्यं क्रयविक्रयकारकं रागद्वेषयुक्तं कामालोभमोहाकुलं तथाः विवदत्सु जनाकीर्णं वशुपूर्णं भक्त्रं पश्यन् सतिविधान् लोकान् प्रसारद राजमन्दिरं प्राप्तो परमतेजस्वी द्वितीय युभास्करः निवारितश्च तत्रैव प्रतिहारेण काष्ठवत् तत्रैव च स्तोद्वारी मोहसेवा मोहमेवानुचिन्तयन् छाया माया माया तपसे चैव समदर्शी महातपाः ध्यानं कृत्वा इथैकान्तेष्टं स्थाणुदिवाचलः तं मुहूर्तामागत्य राज्ञो मात्य कृताञ्जलिः प्रवेशयत्य कक्षां द्वितीयां राजवेश्मनः राज तदा दिव्यं मनोरम्यं पुष्पितं दिव्यपादपं तद्वदं दर्शयित्वा तु कृत्वा चातिथिसत्क्रियां वानमुख्यास्त्रियस्तत्र राजसेवापरायणा गीतावादिकुशलाः कामशास्त्रविशारदाः कामादिस्य सेवार्थं शुकस्य मन्त्रसप्तमाः निर्गतां सन् सदनात् तस्माद् व्यासपुत्रस्तस्तदा पूजित्य पर्याभक्त्या ताभिः स्त्रीभिर्यथाविधि देशकालोत्पन्नेन नानानेतानेनातितुष्टः ततोऽन्तःपुरवासिन्यस्तस्यान्तःपुरकारणं रम्यं चन्द्रस्यामाशुररङ्गनाकां मोहिताः स युवा रूपतावान् कान्तो मधुभासी मनोरमः दृष्ट्वा वातां मुमुहुश्च सर्वास्तं स कामनिव्यापरं जितेन्द्रियं मुनिमत्वा सर्वा सर्वपर्यचरस्तताः आरण्यस्तु शुद्धात्मा मातृभावमकल्पयत आत्मानमोचितक्रोधो नरस्यति न तप्यति पश्यस्तासां विकाराश्च स्वस्थ एव स तस्तिवान् तस्मै शय्यां सुरम्यां च
ददुर्नार्य संस्कृतां प्रार्घ्यास्तरणोपेतां नानोपस्करसंवृतां सकृत्वा पादशोचं च कुशपाणिरतन्द्रितः उपास्य पश्चिम्यां सन्ध्या ध्यानमेवान्वपद्यत मामेकं स्तो ध्यानेषु स्वाप तदन्तरं सुप्त्वा यामद्वयं तत्र चोदतिष्ठत् ततः स्वं पाश्चात्यायामनि यामं ध्यानमेवानुपद्यत स्नात्वा प्रातः क्रिया कृत्वा पुनरास्ते महासमाहित जय जय श्रीमद्देवभागवते महापुराणे अष्टादशसहस्र्यां संहितायां प्रथमस्कन्धे शुकस्य राजमन्दिरप्रवेशवर्णनो नाम सप्तदशोस्तवः। भगवती दुर्गायै अर्पणमस्तु।